श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीसुदर्शनाष्टके पञ्चमश्लोकः। अत्र सांसारिकसकलदुःखनिवारकत्वं प्रतिपाद्यते। अत्र श्लोके भगवतः अरुणारविन्देति रक्तवर्णकमलमेव तदायुधं स्तौति कविरिति उच्यते। धनुजविस्तारकर्तना जनितमिश्राविकर्तना धनुजविद्यानिकर्तना भजदविद्यानिवर्तना अमरदृष्टस्वविक्रमा समरजुष्टभ्रमिक्रमा जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। पदशः अर्थान् पश्यामः। धनुजविस्तारकर्तन। अत्र अस्मिन् श्लोके विशेषतया कर्तन इति पदस्य प्रयोगः बहुधा दृश्यते। छेदक निवारक निरोधक इत्यर्थे प्रयुक्तोऽयं कर्तनशब्दः। कं छेत्ति कं निवारयति इति ज्ञास्यामः वयं। धनुजाः दैत्याः दुष्टाः असुराः तेषां विस्तारः प्रभवाधिक्यम् अथवा तेषां शक्तेः आधिक्यं तेषां संख्यायाः वृद्धिः अपि अर्थात् प्रजननेन वृद्धि इत्यर्थोऽपि गम्यते। अत्र स एव विस्तारः। तस्य विस्तारस्य कर्तन छेदने समर्थः इति धनुजविस्तारकर्तनशब्दस्य अर्थः। धनुजविद्या निवर्तन। धनुजानां दैत्यानां पुनः विद्या तेषां विद्या का माया एव तेषां विद्या। इन्द्रजालमहेन्द्रजालाभिः जालशक्तिभिः वर्तन्ते ते असुराः इति। मिथ्याज्ञानं यत् न वास्तविकं तादृशं ज्ञानं तस्य निवारक। एवञ्च जनितमिश्रा निकर्तन। जनिः नाम जन्म। तमिश्रा तामिश्रा इत्युक्तौ अन्धकारः रात्रिः। ईश्वरचन्द्रविरचित साङ्ख्यकारिकायां विपर्यय अर्थात् विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् इति योगशास्त्रे यत् निर्वचितमस्ति मिथ्याज्ञानं तस्य अज्ञानस्य पञ्चभेदाः उक्ताः। तमः मोहः महामोहः तामिश्रः अन्धतामिश्रः इति। अत्र अयं तामिश्रशब्दः अन्धकारं प्रतिपादयति। एतदप्रस्तुतमत्र तथापि प्रसङ्गवशादुक्तम्। अन्धकार तमिश्र इति शब्दस्य अन्धकारः रात्रिः अज्ञानमिति वा अर्थः। जनि इति तमिश्रस्य जननमरणचक्रमिति अन्धकारस्य विकर्तन यद्वा अन्धकारं प्रति तन्नाशकरूपसूर्य इव। अन्धकारं नाशयितुं सूर्यस्य प्रकाश एव आवश्यकः। अत एव तादृश अन्धकारं प्रति अज्ञानं प्रति तन्निवारकरूपसूर्य इव प्रकाशमान हे सुदर्शन इत्यर्थः। जगदविद्यानिवर्तन जगतः अविद्यानाशक। अमरदृष्टस्वविक्रम अमरैः देवैः दृष्टः ज्ञातः अवलोकितः साक्षात्कृतः इति वा। स्वविक्रम स्वस्य सुदर्शनस्य विक्रमः अथवा सामर्थ्यं देवैः साक्षात्कृतं वर्तते। तदेव उच्यते अमरदृष्टस्वविक्रमशब्देन साक्षात् सुदर्शने एव उक्तः तस्यैव सम्बुद्धिः। देवैः यस्य सामर्थ्यं सम्यक् ज्ञातं तत्तादृश इत्यर्थः। समरजुष्टभ्रमिक्रम समरः अर्थात् युद्धं तेषु युद्धेषु जुष्टः आधृतः भ्रमिक्रम भ्रमणभङ्गी। सुदर्शनः युद्धेषु भ्रमणभङ्गिमया एव प्रहरति खलु। अतः समरेषु स्वीकृतभ्रमणस्वरूप इत्यर्थः गम्यते। तात्पर्यं तावत् दैत्यविस्तारनिवारक दैत्यानां मायादिविद्यानां
घातक अथवा छेदक जननमरणादि अन्धकारम् अज्ञानं कर्तयति यः तस्य सम्बुद्धिः जगतः अविद्याविच्छेदक देवताभिः यस्य पराक्रमः दृष्टः तत्तादृश समरेषु चक्रभ्रमणभङ्गीम् आध्रियते प्रहरणशैली यस्य तत्तादृशः हे सुदर्शन जय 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 विजयी भव इति अस्य श्लोकस्य सारांशः। वन्दे वेदान्तदेशिकं निगमान्तमहादेशिकाय नमः। धनुजविस्तारकर्तना जनितमिश्राविकर्तना धनुजविद्यानिकर्तना भजदविद्यानिवर्तना अमरदृष्टस्वविक्रमा समरजुष्टभ्रमिक्रमा जय जय श्री सुदर्शना जय जय श्री सुदर्शना। धनुजविस्तारकर्तना जनितमिश्राविकर्तना धनुजविद्यानिकर्तना भजदविद्यानिवर्तना अमरदृष्टस्वविक्रमा समरजुष्टभ्रमिक्रमा जय जय श्री सुदर्शना जय जय श्री सुदर्शना।